ॐ अथो कीलकम् ॐ अस्य श्रीकीलकमन्त्रस्यो शिवऋषिः अनुष्टुप् छन्दः महासरस्वतीदेवता श्रीजगदम्बा प्रीत्यर्थं सप्तसती पाठङ्गित्वेन जपे विनियोगः ॐ नमः चण्डिकायै मार्कण्डेयो वाच विशुद्ध्य ज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्ति निमित्ताय नमो सोमार्थधारिणे सर्वमेतद् विजानीया मन्त्राणमभिकीलकम् शोपीक्षेममवाप्नोति सततं जाप्य तत्परः सिध्यन्तु चाटनादीनि वस्तुनि सकलन्यपि एतेन स्तुवतं देवी स्तुत्रमात्रेण सिध्यति न मन्त्रो नौषधं तत्रो न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येतो सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोका शङ्कामिमं हरो कृत्वा नियन्त्रयामासो सर्वमेवमिदं शुभम् स्तुत्रं वैश्चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तिनर्च पुण्यस्य तं यथावह्निजन्त्रणा स्वोपीक्ष्यो मम वाप्नोति सर्वमेवं न संशयः कृष्णाय वा चतुर्दुष्यं मस्तम्या वा समाहितः ददाति प्रतिगृह्णाति नान्योऽस्ति सा प्रसादतिः इत्थं रूपेण कीलेन महादेवेन कीलितं योनिस्कीलं विधायिनं नित्यं जपति सम्पुटं ससिद्ध सगणसोऽपी गन्धर्वो जायते नरः न चैवाप्यष्टतः तस्य भयं क्वापि ह जायते नापमृत्यो वंशजाति मृतो मुख्योमवाप्नुया ज्ञत्वा प्रारभ्य कुर्वता न कुर्वाण विनश्यति ततो ज्ञात्वैव सम्पन्नम् मिदं प्रारभ्यते बुधै सौभाग्यादि च यत्किञ्चि दृश्यते ललनायने तत्सर्वो तत्प्रसादेन तेन जाप्योमिदं शुभं शनौस्तु जाप्यमानेऽस्मिन् स्तुत्री सम्पत्तिरोचकी भवत्येव समग्रापि ततो प्रारभ्यमेवता ऐश्वर्यं यत् प्रसादेन सौभाग्यारोग्यसम्पदा शत्रुहानि परमुख्यः स्तुयति सानिकं जने ॐमिति दिव्याकीलकस्तुत्रं सम्पूर्ण।